इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्य वार्ताः। ह्यः दिवसे नवदिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी नीत्यायोगस्य अर्थशास्त्रिभिः साकं उपवेशनं विहितवान्। श्रीमोदिना 1,000 रूप्यकाणां विविधान्तरदेशीय जलमार्ग परियोजनानां शिलान्यासम् उद्घाटनं च कृतवान्। संसदः अर्थसंकल्पना सत्रं जनवरी मासस्य 31 दिनांके समारप्स्यते। अपि च केन्द्रीय आय व्ययकः फरवरी मासस्य प्रथम दिनांके प्रदर्शयितुं संभावना विद्यते। अपि च क्रीडा वार्तासु। राउरकेलायां FIH हॉकी विश्वचषक स्पर्धायां भारतदलेन स्पेन दलं 2-0 इति अंक अंतरालेन पराजित्य विजयम् अधिगतम्। इदानीं वार्ता विस्तरेण। ह्यः दिवसे नवदिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी नीत्यायोगस्य अर्थशास्त्रिभिः साकं उपवेशनं विहितवान्। उपवेशनमिदं प्रतिकूल वैश्विक परिस्थितीनां मध्ये भारतस्य विकासः इति विषयमालक्ष्य आसीत्। प्रधानमन्त्री प्रोक्तवान् यत् परिवर्तमाने वैश्विक परिदृश्ये प्रविधीकरणम्, ऊर्जा, स्वास्थ्य सुरक्षा, कृषि इत्यादिषु क्षेत्रेष् विविधाः अवसराः उत्पाद्यन्ते। असौ प्रोक्तवान् यत् अवसराणां लाभं प्राप्तं सार्वजनिक निजी क्षेत्रे जनान् कार्याचरणं विचारणीयः। असौ भारते डिजिटल विकासः, फिन्टेक उभयो माध्यमेन समावेशी विकासं प्राप्तुं क्षमता प्रशंसितः। प्रधानमन्त्री भारतस्य विकासे नारीशक्तीनां महत्वं प्रतिपादयन् कार्यबले महिलानां सहभागितां संवर्धनस्य प्रयासस्य चापि आह्वानं विहितः। श्रीमोदी 1,000 रूप्यकाणां विविधान्तरदेशीय जलमार्ग परियोजनानां शिलान्यासम् उद्घाटनं च कृतवान्। अस्मिन् अवसरे प्रधानमन्त्री प्रोक्तवान् यत् देशे 25-उत्तर-100 नद्यः सन्ति, याभि भारते जलमार्ग परिवहन क्षेत्रे महत्यः सम्भावनाः सन्ति। जलमार्गम् अल्पमूल्येषु यातायात सौविध्य प्रदानाय सुगमः माध्यमः अपि अस्ति। सः प्रोक्तवान् यत् प्रशासनं जलमार्गस्य क्षेत्रे विकासकार्याणि कुर्वदस्ति। एतैः विकासकार्ये यातायात, व्यापार, पर्यटनादि क्षेत्राणि वृद्धिम् उपयास्यन्ति। संसदः अर्थसंकल्पना सत्रं जनवरी मासस्य 31 दिनांके समारप्स्यते। अपि च केन्द्रीय आयव्ययकः फरवरी मासस्य प्रथम दिनांके प्रदर्शयितुं संभावना विद्यते। अर्थसंकल्पना सत्रस्य समारम्भः द्रौपदी मुर्मू इत्यस्याः सम्बोधनवचोभिः भविष्यति। सत्रस्य आदिमदिवसे उभाभ्यामपि सदनाभ्याम् आर्थिक सर्वेक्षणं प्रदर्शयिष्यते। सत्रमिदं संवत्सरस्यास्य अप्रैल 6 दिनांकं यावत् प्रचलिष्यति। अपि च 66 दिवसेषु 27 उपवेशनानि भविष्यन्ति। संसदीय कार्यमन्त्री प्रह्लाद जोशी प्रत्यपादयत् यत् फरवरी मासस्य 14 दिनांकात् मार्च मासस्य 12 दिनांकपर्यन्तं सामान्य अवकाशः भविष्यति। राउरकेलायां FIH हॉकी विश्वचषक स्पर्धायां भारतदलेन स्पेन दलं 2-0 इति अंक अंतरालेन पराजित्य विजयम् अधिगतम्। अस्यां श्रृंखलायां न्यूजीलैंड दलं चिलीदलं विरुद्ध क्रीडिष्यति। अपि च नीदरलैंड्स मलेशिया दलयोः क्रीडाद्वन्द्वं भविष्यति। भुवनेश्वरे बेल्जियम कोरिया दलयोः मध्ये स्पर्धा भविष्यति। अनन्तरं जर्मनी दलस्य स्पर्धा जापान दलेन साकं भविष्यति। इदानीं वार्ता पुनरेकवारम्। यदिवसे नवदिल्ल्यां प्रधानमन्त्री नरेन्द्र मोदी नीत्यायोगस्य अर्थशास्त्रिभिः साकं उपवेशनं विहितवान्। श्रीमोदिना 1,000 रूप्यकाणां विविधान्तरदेशीय जलमार्ग परियोजनानां शिलान्यासम् उद्घाटनं च कृतवान्। संसदः अर्थसंकल्पना सत्रं जनवरी मासस्य 31 दिनांके समारप्स्यते। अपि च केन्द्रीय आय व्ययकः फरवरी मासस्य प्रथम दिनांके प्रदर्शितुं संभावना विद्यते। इति वार्ताः।